ॐ श्रीदुर्गायै नमः। अथ एकादशोऽध्यायः। ध्यानम्। ॐ बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनतययुक्तां स्मिरमुखीं वरदां कुशपाशाभीतिकरां प्रभजे भुवनेशीम्। ॐ ऋषिरुवाच दिव्याहते तत्र महासुरेन्द्रे चन्द्रः शूरबह्निपुरोगमास्तां कात्यायनीं तुष्टपुरीष्टलाभा विकासि वक्त्राज विकासिताशा देवी प्रपन्नावति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य आधारभूता जगदष्टमेका महीस्वरूपेण यतः स्थितासि अपां स्वरूप स्थितया त्वयैतदाप्यायते कृष्णमलङ्घ्यवीर्येण त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि मायां सम्मोहितं देवि समस्तमेतत् तं वै प्रसन्ना भुवि मुक्तिहेतुः विद्या समस्ता स्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूजितमम्बयैतत् का ते स्तुतिः स्तव्यपरा परोक्तिः सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तूयते का वा भवन्तु परमुक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गते देवी नारायणि नमोऽस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्य परतौ शक्ति नारायणि नमोऽस्तुते सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते सृष्टिस्थितिविनाशानं शक्तिभूते सनातने गुणाश्रये गुणमये नारायणि नमोऽस्तुते शरणागतदीनार्थ परित्राणपरायणे सर्वस्यार्ति हरे देवी नारायणि नमोऽस्तुते हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणि कौशाम्भाक्षरिके देवी नारायणि नमोऽस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते मयूरकुक्कुटभृते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणि नमोऽस्तुते शङ्खचक्र गदासार्ग गृहीत परिमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोऽस्तुते गृहीतो ग्रहमाचक्रे दंष्टोद्धृतवसुन्धरे वराहरूपिणि शिवे नारायणि नमोऽस्तुते नृसिंहरूपिणुग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते किरीटी महाभद्रे सहस्रनयनोज्ज्वले पृत्रप्राणहरे चैन्द्रे नारायणि नमोऽस्तुते शिवदूतिस्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तुते द्रंष्टाकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टि स्वधे ध्रुवे महारात्रि महाविद्ये नारायणि नमोऽस्तुते मेधे सरस्वती वरे भूति भ्रवितामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तुते सर्वस्वरूप्य सर्वेशे सर्वशक्ति समन्विते भयभ्यस्त्राहिनो देवी
दुर्गे देवी नमोऽस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पुनः सर्वभीतिभ्यः कात्यायनि नमोऽस्तुते ज्वालाकरालमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमोऽस्तुते हिनस्ति दैत्यतेजांसि स्वनेना पुर्यया जगत् सा घण्टा पातु नो देवी पापेभ्यो नः सुतानिव असुराश्रीग्वसा पङ्क चर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वं दता वयं रोगानशेषा न पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वमाश्रितानां न विपन्नराणां त्वमाश्रिता ह्या श्रयतां प्रयान्ति एतत् कृतं यद् कदनं तवाद्य धर्मद्विषां देवी महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिकेतत् प्रकरोति कान्याम् विद्यासु शास्त्रेषु विवेकदीपे स्वाद्येषु वाक्येषु जगात्वदन्याम् ममत्वगर्ते तिमहन्धकारे बिभ्रामयत्ते तदतीव विश्वम् रक्षांसि यत्रो द्रविशासनागा यत्रादयो दस्युबलानि यत्र दावानलो यत्र तथा धिमध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः देवी प्रसीद परिपालय भीतेर्नित्यं यथा सुरवधा दधुनैव सद्यः पापानि सर्वजगतां प्रशमं नयासु उद्पातपाकजनितां समहोपसर्गान् प्रणतानां प्रसीद त्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासिनामिते लोकानां वरदा भव यद्युवाच वरदाहं सुरगणा वरं यन्मानसेत्सधं तं वृणुध्वं प्रयच्छामि जगदामुपकारकं देवांचुः सर्वबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनं दिव्युवाच वैवस्वतीन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भशैवान्या उत्पत्स्यते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनीं पुनरप्यति रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तांस्तु दानवान् भक्षयन्त्या सतानुग्रान् वैप्रचित्तान् महासुरान् रक्तदन्ता भविष्यन्ति दाडिनी कुसुमोपमाः ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तु व्यवहरिष्यन्ति सततं रक्तदन्तिकां भूयश्च शतवार्षिक्या मनावृष्ट्या मनम्भसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्ययो निजाम् ततः सतेन नेत्राणां निरीक्षिष्यामि यन्मुनिं कीर्तयिष्यन्ति मनुजा शताक्षीमिति मां ततोऽहमखिलं लोकमात्मदेह समुद्भवैः वरिष्यामि सुराः साकैः प्रावृष्टेः प्राणधारकैः साकं भरीति विख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यं महासुरं
दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनस्ताहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां प्राणकारणा तदा मां मुनयः सर्वे स्तुष्यन्त्या नम्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा ऋणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्ख्ये यषट्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरं भ्रामरिति च मां लोकास्तदा स्तुष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदवतीर्याहं करिष्याम्यरीक्षं क्षयम् हरिः ओम तत्सत्। श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये एकादशः।